वेदाय नीलोत्पलदलाभास सामवेदो हयानः अक्षमालान्वितो दक्षे वामे कम्बुधर स्मृतः ॐ अग्नवो निष्ठमाभरद्युम्नामस्मभ्यमद्धिगो प्रणोराये पणीयासे रत्सिवाजाय पन्था यदि वीरो अनुष्यादग्निमिन्धेनमर्त्यः आयुर्वर्धव्यमानुषक्षर्मा रक्षीतदैव्यम् त्वेषस्ते धूमरण्वदीभिः सञ्शुक्र आदातः सूरो न हि द्यूता त्वम् नृपाभाभागरोचसे त्वम् हि क्षयिता पद्यशोम्ये मित्रोणपत्यासे त्वम् विदर्षाणे श्रावो वसो पुष्टिन्न पोष्यसि प्रादारग्निः पुरप्रियो विषस्ता वेतातिथिः विश्वे यस्मिन्नमर्त्ये हव्यम् मर्ता स इन्धते यद्वा हि ठन्दादग्नये बृहदर्च विभावसो महिषी वद्वद्रायीस्त्वद्वाजा उदीरते विशो विशो वो अतिथिम् वादयन्तः पुरप्रियम् अग्निम् वोदुर्यम् वदस्तूषे शूषस्य मन्मभिः रेहाद्वायो हि भाणवेर्च देवायाग्नये यम् मित्रन्न प्रशास्ताये भर्ता सोदाधीरे पूरः अग्रन्वृत्रहन्तामञ्ज्येष्ठामग्निमानावम् यस्मश्रुधर्मन्नार्क्षे बृहदनीता युध्यते जातः परेण धर्माणा यत्सवृद्भिः सह भुवः पीता यत्कश्यपश्याग्निः श्रद्धा माता मनोक्ताभिः सोमम् राजानम् वरुणामग्निमन्वारभामहे आदित्यम् विष्णुम् सौर्यम् ब्रह्माणम् च बृहस्पतिम् ईता येता उदारोहन् देवः पृष्ठान्यारोहन् प्राभोर्जायो यथा पथोद्यामङ्गीरसो ययुः राये अग्ने माहे त्वादानाय समिधीमहि ईडिष्वाहि महे वृषन्द्या वाहोत्राय पृथिवी दधन्वे वाय दीवानो वोचद्ब्रह्मे देवे रोदते पारिविश्वानि काव्यानेमिश्चक्रमि वा भुवते प्रत्यग्ने हरसा हलश्रेणाहि विश्वातस्परी यादुधानस्य रक्षासो बालन्योऽब्रवीर्यम् त्वमग्ने वसोऽ गृहा रुद्राङ्गादित्याम् भूत यदा स्वधारम् जानम् मनुजातम् गृहसत्पृशम् पुरुत्वादाशिवाङ्गोचे पण्यम् पण्यामित् सोदाराः पण्यम् मन्यमे सोदाराः आधाद मादियाय सोमम् वे रासो Yeah.
वसोदमन्धाये पिपासुको नामोदरो Oh,
प्रणाम
यन्ति वैरानुषाग येषा इन्द्रो युवा इह देवानामिदवो महद्भावो ताद
Ah.
शास्त्रं सपर्यति हैहि यैहि आहै हिया प्रहोष
इन्द्रो अनयद्रिताये महीरापा महीरापा वर्णन्दामः तत्रापोषा पोषा भुवत्सखा दोर्धयाये तिमरुताः धाम
इन्द्रमभाहि प्रगायता इह विश्वासाहंशा क्रतो इह मन्धा युष्ठञ्च इह Yeah.
अयमो पालयर्थः हरिहि वायमत्वादतिदर्था इन्द्रत्वायन्द्रशाखायाः Oh, God.
श्रीवासाय मंगलम्।